सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कञ्चन ग्रामं कश्चन विख्यातः सिद्धपुरुषः आगतः। तस्य दर्शनार्थं बहवः जनाः आगच्छन्ति स्म। तस्मिन् एव ग्रामे 3 युवकाः आसन्। जीवने कोऽपि गुरुः तु आवश्यकः एव। वयम् एतस्मादेव किमपि साधनम् उपदेशं वा स्वीकुर्याम इति मत्वा ते 3 अपि सिद्धपुरुषेण मेलितुं गताः। सिद्धः तेभ्यः किमपि साधनाकार्यं दत्तवान्। तदनन्तरं ते 3 अपि आनन्देन स्वगृहं गताः। बहूनि वर्षाणि अतीतानि, किन्तु 3 एकः अपि न कमपि विशेषम् अनुभूतवान्, न कोऽपि भौतिकलाभः वा प्राप्तः। अतः ते 3 अपि युवकाः निराशाः जाताः। केभ्यश्चित् वर्षेभ्यः अनन्तरं सः एव सिद्धः तं ग्रामं प्रत्यागतः। एते 3 पुनः तं मेलितुं गताः। नमस्कारानन्तरं तैः उक्तं, श्रीमन्, भवता अस्मभ्यं साधनाकार्यं प्रदत्तम् आसीत्, किन्तु अस्मासु कस्यापि कापि विशेषानुभूतिः नास्ति, न वा आत्मिकं समाधानम् अस्माभिः प्राप्तम्। सिद्धपुरुषेण तु पूर्वमेव आत्मज्ञानेन सर्वं ज्ञातमासीत्। प्रथमं शिष्यं सः अवदत्, भवान् अतीव श्रद्धया प्रतिदिनं साधनं करोति स्म, किन्तु वर्षत्रयं यावदपि न कोऽपि विशेषानुभवः प्राप्तः इत्यतः भवान् साधनं त्यक्तवान्। 12 वर्षात्मकं साधनं तपः उच्यते। भवता तु तपसः 1/4 पूर्णीकृतः, अतः एव फलं न प्राप्तम्। द्वितीयं शिष्यम् उद्दिश्य सः उक्तवान्, भवान् तु एतावत् पर्यन्तमपि निरन्तरतया साधनकार्यं कृतवान्, किन्तु साधनविषये या श्रद्धा, आस्था, भक्तिः वा अपेक्ष्यते सा तु भवति न दृश्यते। साधनमेव तारयिष्यति भवसागरात् इत्यत्र तु भवतः विश्वासः एव नास्ति। तृतीयं शिष्यं पश्यन् सः अवदत्, यदा व्याधिना दुःखेन वा आतुराः भवामः तदा एव अस्माभिः ईश्वरः यथा स्मर्यते तथा साधना क्रियते चेत् किं प्रयोजनम्? भवान् अतीव प्रेम्णा ईश्वरं भजते, किन्तु कदा? सप्ताहे, मासे वा एकवारं ननु? साधनकाले अनुशासनमेव न पालितं भवता इति। सर्वेषां दोषदर्शनानन्तरं सिद्धः पुनः प्रत्युवाच, एकं योगसूत्रमस्ति, सा तु दीर्घकालनैरन्तर्यसत्कारासेवितो दृढभूमिः इति। वयं यत् साधनं कुर्मः तद् दीर्घकालं यावत् निरन्तरतया श्रद्धया च करणीयम् इति अस्य तात्पर्यम्। एते 3 घटकाः सम्मिलिताः भवेयुः चेदेव फलप्राप्तिः।